ॐ एनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अथ पाणिनीय शिक्षा। अथ शिक्षां प्रवक्ष्यामि पाणिनीयमतं यथा शास्त्रानुपूर्वं तद्विद्यात् यथोक्तं लोकवेदयोः प्रसिद्धमपि शब्दार्थम् अविज्ञातमबुद्धिभिः पुनर्व्यक्तीकरिष्यामि वाच उच्चारणे विधिम् त्रिषष्टिश्चतुष्षष्टिर्वा वर्णाश्रम्भुमते मताः प्राकृते संस्कृते चापि स्वयं प्रोक्ताः स्वयंभुवा स्वरा विंशतिरेकश्च स्पर्शानां पञ्चविंशतिः यादयश्च स्मृता ह्यष्टौ चत्वारश्च यमाः स्मृताः अनुस्वारो विसर्गश्च कफौ चापि पराश्रितौ दुःस्पृष्टश्चेति विज्ञेयो नृकारप्लुत एव सः आत्मा बुद्ध्या समेत्यार्थान् मनो युङ्ते विवक्षया मनः कायग्निमाहन्ति सः प्रेरयति मारुतम् मारुतस्तूरसी चरन् मन्द्रं जनयति स्वरम् प्रातः समनयोगं तं छन्दो गायत्रमाश्रितम् कण्ठे माध्यन्दिनयुगं मध्यमं त्रैष्टुभानुगम् तारं तार्तीयसवनं शीर्षण्यं जागतानुगम् सोदीर्णो मूर्ध्न्यविहतो वक्रमापद्यमारुतः वर्णाञ्जनयते तेषां विभागः पञ्चधा स्मृतः स्वरतः कालतो स्थानात् स्वरतः कालतस्थानात् प्रयत्नादनुप्रदानतः इति वर्णविदः प्राहुः निपुणं तन्निबोधत उदात्तानुदात्तश्च स्वरितश्च स्वरास्त्रयः स्वरो दीर्घः प्लुत इति कालतो नियमा अचि उदात्ते निषादगान्धारौ अनुदात्तर्षभदैवतौ स्वरितः प्रभवाह्येते षड्जमध्यमपञ्चमाः अष्टौ स्थानानि वर्णानाम् उरः कण्ठः शिरस्तथा जिह्वामूलं च दन्ताश्च नासिकोष्ठौ च तालु च ओभावश्च विवृत्तिश्च शशसारेफ एव च जिह्वामूलमुपध्मा च गतिरष्टविरोष्मणः यज्ञोभावप्रसन्धानमुकारादिपरं पदम् स्वरान्तं तादृशं विद्यादन्यव्यक्त विद्यात् अन्यद्व्यक्तमूष्मणः हकारं पञ्चमैर्युक्तम् अन्तःस्थाविश्च संयुतम् औरस्यं तं विजानीयात् कण्ठ्यमाहूरसंयुतम् कण्ठ्यावहाविचुयशास्तालव्या ओष्ठजा स्यूर्मूर्धन्या ऋतुरसा दन्त्या ऋतुरसा स्मृताः जिह्वामूले तु कुः प्रोक्तो दन्त्योष्ठो अस्मृतो बुधैः ऐतु कण्ठतालव्या औ कण्ठोष्ठजौ स्मृतौ अर्धमात्रा तु कण्ठस्य एकारैकारयोर्भवेत् ओकारोकारयोर्मात्रा तयोर्विवृतसंवृतम् संवृतं मात्रिकं ज्ञेयं विवृतं तु द्विमात्रिकम् घोषा वा संवृता सर्वे
अघोषा विवृतस्मृताः। अयं भागः अस्माभिः पूर्वं पठितः विद्यते। अधुना ततः अग्रे अनुसरामः। हम्म। अनुस्वार उच्चारण विषयकम् अस्माभिः श्लोकद्वयं पठितं, तदपि एकवारं पठामः। स्वराणामुष्मणां चैव विवृतं करणं स्मृतं, तेभ्योऽपि विवृता वेङ्गौ ताभ्यामैचो तथैव च। अनुस्वारयमाणां च नासिकास्थानमुच्यते, अयोगवाः विज्ञेया आश्रयस्थानभागिनः। अयोगवाहाः आश्रयस्थानभागिनः भवन्ति इति उक्तं। तत् स्वरः भवेत्, अनुस्वारः वा भवेत्, जिह्वामूलीयः अथवा यमाः, उपध्मानीयः इत्यादिकाः वर्णाः आश्रयस्थानभागिनः भवन्ति। नाम तस्मात् प्राक् विद्यमानः स्वरः कः, तं स्वरं गृहीत्वा अथवा तस्य स्वरस्य स्थानं गृहीत्वा अस्य अनुस्वारस्य अपि स्थानं, विसर्गस्य अपि स्थानम् अयोगवाः आश्रयस्थानी भवति इति अर्थः। अनुस्वारस्य उच्चारण विषये एवं उक्तमासीत् यत् अनुस्वारस्य अन्यत्र परसवर्ण व्यवस्था वर्तते। नाम कुत्र कुत्र हकार, शकार, षकार, सकार एतान् चतुर्वर्णान् विहाय चत्वारः वर्णाः हकारः, शकारः, षकारः, सकारः एतान् विहाय अन्यत्र सर्वत्रापि परसवर्ण व्यवस्था वर्तते। फॉर एग्जाम्पल अत्र गंगा इति शब्दः वर्तते। अत्र गंगा इत्यत्र अनुस्वारः गम इत्यत्र अनुस्वारः विद्यते, तस्य परसवर्ण व्यवस्था वर्तते। तथैव चञ्चलं, घण्टा, दन्तः, पंपा इत्यादिषु सर्वेषु स्थानेषु नाम परवर्णः यदि वर्गीयवर्णः भवति तदा तत्र परसवर्ण व्यवस्था वर्तते। किन्तु हकार, शकार, मूर्धन्य शकार तथा सकार परेषु यदि एतादृशेषु वर्णेषु परे अथवा हकार, शकार, षकार, सकार परे अनुस्वारः तु नित्यम् अनुस्वार एव, तस्य उच्चारणम् अपि नासिकया एव कर्तव्यं, तत्र किञ्चित् विकल्पो न वर्तते इति अर्थः। तत्र विद्यमानः हकारः तस्य उच्चारणं कीदृशं करणीयम् इति समस्या, प्रश्नः भवति। तस्य उच्चारणं कथं भवेत्, तस्य कृते अग्रिमः श्लोकः विद्यते। केवलं हका नाम अनुस्वारः विद्यते, अनुस्वारात् परं यदि हकारः वा शकारः वा मूर्धन्यषकारः वा सकारः विद्यते तदा अनुस्वारस्य उच्चारणम् एवं भवति। तस्य कृते श्लोकः अलाभु वीणा निर्घोषो दन्त्यमूल्यस्वराननु, अनुस्वारस्तु कर्तव्यो नित्यं शशसेषु च। अनुस्वारस्य उच्चारणं नित्यं कर्तव्यः, अनुस्वारः नित्यवक्तव्यः इति तात्पर्यं। कदा रो रो इत्यस्य अर्थः भवति हकारः परे विद्यते चेत् अथवा रकारे परे अथवा शकारे, शकारे, सकारे परे सति अनुस्वारस्य उच्चारणं नित्यं कर्तव्यः इति उच्यते। किन्तु तस्य नादः, तस्य ध्वनिः कीदृशः भवेत् तद्विषये उच्यते। अलाभु वीणा निर्घोषः। अलाभु इति अयं पदार्थः, तेन निर्मिता वीणा, वीणा जानन्ति सर्वेपि जानन्ति। केन निर्मीयते चेत् अनेन फलेन तस्य सः वर्तुलाकारभागः अनेन फलेन निर्मीयते, अलाभु वीणा। तस्य निर्घोषः कीदृशः भवति, यदि वीणां वादयामः चेत् तस्य निर्घोषः यादृग् भवति
तादृक् उच्चारणं तस्य भवेत् अनुस्वारस्य भवेत्। अलाभवीणा निर्घोषः यथा भवति दन्त्यमूल्यः स्वरान् अनुगः तद्वदेव अनुस्वारः वक्तव्यः उच्चारणीयः। किन्तु कदा? यदा हकारः अथवा रकारः परे विद्यते अथवा शकार सकार सकार परे विद्यते चेत् तत्र तथा उच्चारणं भवति। तदेव स्पष्टीकृतं। यथा अलाबुका निर्मिता वीणा वाद्यते तादृशः निर्घोषः अथवा नादः रणनं समानार्थिनः शब्दाः। यथा रणनं यथा भवति तद्वदेव इति अर्थः। पुनः कथं भूतम् उच्यते दन्त्यमूल्यः। किञ्चित् दन्त्यमूल्ये अस्माकं जिह्वास्थानं जिह्वा यदि दन्तस्य मूलभागः यः विद्यते पृष्ठतः दन्तस्य मूलभागः तस्य किञ्चित् तत्र किञ्चित् स्पेस् दत्वा उच्चारणं करणीयम्। यथा भवन्तः संहति संरम्भः वंशः धनुषि कंसः एतेषाम् उच्चारणकाले अनुस्वारस्य उच्चारणं कथं भवति? केवल नादः बहिर् आयाति। हम्म अपि न उच्चारणीयम्। एतादृक् वीणायाः यथा नादः भवति तादृक् नादः। अयम् अनुस्वारः सर्वत्र स्वरान् अनुसरति नाम तस्य पृष्ठतः स्वराः तु विद्यन्ते एव। यथा संहति इत्यत्र अकारः विद्यते स्वरात् अनुस्वारात् प्राक्। संरम्भः अत्र तु पुनः अकारः विद्यते एव। अत्र वकारात् अकारः विद्यते एव। धनुषि अत्र उ इति स्वरः विद्यते एव। नाम अयम् अनुस्वारः सर्वदा स्वरान् अनुसरति इति कृत्वा अनुस्वार अपि स्वरादि इति शब्देन अपि ज्ञायते। स्वरः आदौ विद्यते यस्य सः स्वरादि इति। मतलब अनुस्वार के पहले कोई ना कोई स्वर होना ही होना है। देयर हैज टू बी स्वर प्रिसीडेड। द अनुस्वार शुड बी followed preceded by swara, not followed, preceded by swara always. Okay, and तेन आश्रयस्थानित्वं सूच्यते। यदि अत्र अनुस्वारात् प्राक् अकारः विद्यते तस्य अकारस्य स्थानं किं? कण्ठस्थानम् इति कृत्वा सः अनुस्वारः अपि कण्ठनासिक्य इति उच्यते। यदि अकार अनुस्वारात् पूर्वं यदि उकारः विद्यते उकारस्य स्थानम् ओष्ठ्य इति स्थानं विद्यते इति कृत्वा सः अनुस्वारः आश्रयस्थानिनः भूत्वा तत्र ओष्ठ्यनासिक्य इति तस्य उच्चारणस्थानं भवति इत्यर्थः। दन्तमूल्यत्वेन जिह्वायाः दन्तमूले स्पर्शः स्यात् इति अर्थः। दन्तमूल्यः नाम किं? जिह्वा यद्भवति जिह्वायाः अग्रभागः तस्य स्पर्शः दन्तस्य मूलभागः यतः दन्ताः निष्पद्यन्ते उत्पन्नाः भवन्ति नाम सः न दर्शयितुं शक्नोमि। एवं चिन्तयन्तु एषा जिह्वा वर्तते एते दन्ताः दन्तानां मूलभागः अयम्। तालोः किञ्चित् अधः भागः तत्र एवं जिह्वा गच्छति स्पर्शमपि न करोति। एवं गत्वा यदि एवं साउंड नादं जनयति चेत् सः अनुस्वारः इति ज्ञातव्यः। तथैव प्रतिशाख्यं ग्रन्थः विद्यते तत्र एवम् उच्यते स्वर अनुस्वारोष्मणाम् अस्पृष्टं स्थितं नाम किम्? एवं विवृत्तत्वम् अनुस्वारस्य उक्तं भवति नासिक्यम्। यथा भवन्तः संहति संरम्भः वंशः धनुषि कंसः एतेषाम् उच्चारणकाले अनुस्वारस्य उच्चारणं यथा कुर्वन्ति अम् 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 इति साउण्ड् आयाति सः साउण्ड् एव अनुस्वारः इति अर्थः। इतोपि किञ्चित् अनुस्वारविषये एव उच्यते। Sorry, I'm unable to understand. You're saying that if the tongue goes behind the teeth and it doesn't quite touch the back of the teeth, that sound is what happens for Anuswara when it's followed by ha, ra, shwa,
sh, Ah, like that, right? But yes. I don't see in samhati, I don't see tongue even going near the teeth. Samhati, not samhati. Oh, can you say it one more time? Samhati. Sanghati. Oh my God. Okay. Samhati is not correct pronunciation. There should not be Oshta touch, should not be there. Sanghati. Ma is different and Anuswara is different. While pronouncing ma, you will saying like your movement will be appearing in your Oshta, some. Mm-hmm. That is ma, not Anuswara. Oh. Similarly, Sangrambha, Anshah, Dhanu, Sure. there you can understand. Right? I've been saying all this wrong ucharana all this time. It happens. That's why he said that, for people like me, he's teaching. Yes. Panini is doing Pratijna, not that. Okay. Anyway, next. अनुस्वारे विवृत्यां तु विरामे चाक्षरद्वये द्विरोष्ठौ तु विगृह्णीयात् यत्रोकारवकारयोः. Now they are saying about our osht, they should be separated while pronouncing few things. For example, while pronouncing anuswara, while pronouncing vivritti, vivritti in the sense when there are two swaras coming together. If they are coming together, but they are not, sanyukta. Like for example, deva, ayantu, and virama, when there is a virama, the avasanam is there. Or if there is a sanyukta akshara, before that our oshta should be separated. For example, anusware pare sati, तत्र किं भवेत् ओष्ठ्यौ विगृह्णीयात्. There should be vibhag, not touch. The oshta should not be touched. Auhah, auhah, while pronouncing that. Syuhah, hausah. While pronouncing these words, if you see, while pronouncing that anuswara, that oshta bhaga is not going, it is not touching. In previous example, if you see samhati, some, if you are touching that, if your lips are touching each other, then that is not correct pronunciation. Because अनुस्वारे परे सति तेषाम् उच्चारणं तथा न भवेत्. अनुस्वारे तथा उच्चारणं न भवेत्. अहः, वहाँ अपने जो ओष्ठ है वो हमेशा सेपरेटेड होने चाहिए. संहः, औषः, they can close, they can come close, but they should not be touched. That is the idea. Okay. इत्यादौ अनुस्वारे परतः पूर्वस्वरस्य, पूर्वस्वरः अविद्यते खलु, तस्य उच्चारणवेलायाम् ओष्ठौ पृथक् भवेत्. अ ये प्रोनाउंस करते समय सिंह भी विद्यमान ई जो है उसका उच्चारण करते समय ओष्ठ एक साथ नहीं आने चाहिए. वो है आइडिया. अनुस्वार यदि है, अनुस्वार के पूर्व जो विद्यमान स्वर होता है वो उसका उच्चारण करते समय जिह्वा, ओष्ठ भाग, वो एक दूसरे को स्पर्श नहीं करना चाहिए दोनों ने. औहः, सिंहः, ई, हंसः, वहां फिर से आया है. ठीक है. तथैव विवृत्त्यां, विवृत्ति नाम किं स्वरद्वयस्य सह अवस्थितिः विवृत्ति इति शब्देन कथ्यते. विवृत्त्यां, विवृत्तौ नाम जहां दो स्वरों की एक साथ अवस्थिति है. देवा, वस्तुतः देवाः आयान्तु इति भवेत्, किन्तु विसर्गस्य लोपो अभूत्. तेन देवा आयान्तु, देवा आयान्तु ऐसा शब्द बोलते समय वहां क्या नहीं है, ओष्ठ एक साथ जुड़े हुए नहीं है. कैसे होने चाहिए वो? ओष्ठौ विगृह्णीयात्, तत्र किं भवेत्, विभागः भवेत्, अथवा तत्र विभज्य उच्चारणं करणीयम्. देवा आयान्तु, दे आर नॉट गेटिंग टच टू इच अदर. तथैव विरामे,
यदि पदस्य विरामः विद्यते, अग्रे किमपि वर्णः वा पदं वा न विद्यते, तत्र पुनः किं भवेत्? रामः, ओष्ठयोः मध्ये ग्याप् भवेत्. I have a question about Deva Ayantu. Hmm. There is no Anuswara there, that is, there is a Regarding no there. if there is Anuswara, then Oshta should be separated. They should not touch each other. If there is a Vivrutti in the sense two swaras are coming together, Sandhi is not happening in between. Sandhi has already happened, and if they are not connected, that time also your Oshta should not be touched. It should be like open. If there is a Virama, if there is a Pada, and after that pada, if there is no letter, no varna, no, not any another padam, जैसे कि राम राम ऐसा पद है, उसके आगे कुछ आया नहीं, तो उस समय अंतिम जो विसर्ग है, विसर्ग के बाद आपके ओष्ठ कैसे होने चाहिए? अनटच्ड होने चाहिए, ओपन होने चाहिए. ओके. एंड अक्षर द्वये, if there is a aksharadvayam, in the sense if there is a samyuktakshara in front. For example, let's what example we can take? Ra dvaye, chakshara dvaye. Let's take this example only. Dva. Here there is a samyuktakshara, conjunct consonants. So while pronouncing this ra, there should be untouched. After pronouncing ra, there should be little, untouched akara, akshara dvaye. If you pronounce akshara dvaye, it's going to be wrong. That is the idea. If you say deva or antu, that is not correct pronunciation. That is the basic idea. ये सब basic idea ही है, लेकिन वो शब्द word में डाल करके हमें थोड़ी clarification दे रहे हैं. So how do you say Deva Ayantu? Deva Ayantu. This is the normal pronunciation. If somebody is pronouncing like Deva Ayantu, if he is, he is putting or he is roasted together, then that is not correct. I am too, like that. Okay. These things we already, pronounce correctly only, but we don't know the rules. That is the idea. So Ramaha, Ma, the Oshta is touching each other. After Ma, there is a Anuswara, there is a Visarga, right? Visarga. That her. Ramaha. There is not, they are not touching each other, right? For the her. After Virama, they are saying, right? No, but you're not talking about the ma sound there. You're talking about the her sound. Her sound. Last letter we have to, get it. Ma, after ma there is a, then there is a visarga, right? ma pronounce करते समय तो टच होगा ही होगा, क्योंकि वो ओष्ठ है. उसके बाद आने वाला जो ह, अह, ओ है, उसका प्रोनाउंसिएशन करते समय ऐसा ही करना पड़ेगा. राम, तो वहां ओष्ठ विवृत्तौ भवेत्. In the sense they should not be touched. That is the basic idea. Okay, these are simple things. We actually when we pronounce, excuse me, when we pronounce Ramah, that means ma we have to pronounce halant, and right away halant ma, then ma is attached with a, halant ma will join with a, and then visarga. No, say normally ma is halant only, or is included in that, it becomes purna, Ramah. रामः शब्द हम जैसा बोलना है वैसे ही बोलेंगे, केवल वो क्या बता रहे हैं, आप जब रामः शब्द बोल रहे हो उसके बाद यदि कोई भी वर्ण नहीं आता तो उस समय क्या होता है, हमारे जो लिप्स है वो ओपन रहते हैं. एक राम शब्द के बाद यदि कुछ आ रहा है, जैसे रामः खादति, रामः पिबति, लेट्स से रामः पिबति, तो वहां उसका ये जो लिप्स है उसमें थोड़ा सा चेंज आ जाएगा. यदि रामः चलति शब्द है तो लिप्स में वहां कुछ चेंजेस आपको दिखेंगे.
रामः चलति। यदि चलति पद है वो गैप लेकर के बोल रहे हैं तो वो डिफरेंस नहीं दिखेगा। रामः लिप्स विल बी ओपन, चलति। इफ यू आर प्रोनाउंसिंग टुगेदर, you are not giving gap or virama in between, then there would be some change in the sense. Let's take the example. Mm, let's take patham is a word. Patham patati. पाठम पठति। तो ये पाठम शब्द प्रोनाउंस करते समय वहां पाठम यदि शब्द उसके बाद यदि विराम आता है, अवसान आता है, वर्ण आते ही नहीं, तो पाठम प्रोनाउंस करके वहां जो अनुस्वार बोल रहे हो वहां ओष्ठ्य दोनों खुले रहेंगे, दोनों ओष्ठ खुले रहेंगे, पाठम ऐसा रहेगा, है ना। और उसके बाद यदि कोई लेकर आ रहा है जैसे कि पाठम पठति, तो वहां पाठम ऐसा ना करते हुए वहां क्या बन जाएगा, पाठम पठति, वहां क्लोज हो जाएंगे ओष्ठी भाग, पाठम पठति। ओके, इफ यू आर ओनली प्रोनाउंसिंग पाठम तो वहां पाठ शब्द है, उसके ऊपर यदि अनुस्वार रखा है तो उसका प्रोनाउंसिएशन ऐसा होगा, ओष्ठ खुले रहते ऊपर। यदि आप हलन के म लिख रहे हो तो वो बन जाएगा पाठम। So that is a very little difference. Okay. Next श्लोक is very simple श्लोक. Like when we pronounce Vasudeva Devam, so after Devam, हाँ, our ost will be closed, not open. वसुतं देवं कम सचाणूरमर्दनम। देवम तो वहां अनुस्वार है तो देव ऐसा होना चाहिए। हाँ, उसके परे जो भी ये क्या होता है अनुस्वार का पर ये आश्रय स्थानी न होता है तो उसका आगे पीछे का वर्ण लेकर के उसमें परस वर्ण हो जाता है। तो उस बात को ध्यान में रखते हुए केवल यदि अनुस्वार का उच्चारण करना है तो ओनली वे नासिका। इफ देयर इज अ पर लेटर, कृष्णम क्या था वो, वसुदेव सुतम देवम, सुतम इसमें जो अनुस्वार दिया है उस अनुस्वार के बाद द आया, तो ये द आने के बाद क्या होता है, वो जो अनुस्वार होता है वो परसवर्ण में चेंज हो जाता है। वहां कुछ भी विकल्प नहीं है, परसवर्ण हो जाता है। तो वहां बन जाएगा वसुदेव वसुतम देवन, क्या था वो, वसुदेव वसुतम देवम ऐसा बन जाएगा, सुतम देवम ऐसा बन जाएगा। यहाँ देवम ये जो पद आ रहा है उसमें उसका बाद यदि विराम है तो देवम, दो वे you can pronounce. If you are pronouncing anuswara, that time ushta will be open. And if you are putting ma, halantya ma, then devam ऐसा होगा, देवम अथवा देवं ऐसा होगा। When you say virama, what is that? What do you mean by that? Virama. Virama means the word has end or it is ended, and if in front of that varna, that pada, if there is no varna, for example, let's say this pidayat. Pidayat is a padam. After that period, there is no varna, no letter, no padam, another padam. So this is called avasanam. This part, the gap, is called avasana. Okay. तो जो स्पेस है उसके बाद आने वाला उसको अवसान बोलते हैं या विराम बोलते हैं, है ना। तो यदि विराम आगे है उसके आगे उसका पहला वाला जो लेटर रहेगा उसका प्रोनाउंसिएशन करने के बाद आपके ओष्ठ खुले रहेंगे, उसके बाद ओष्ठ खुले रहेंगे, वो जगह ओष्ठ खुले रहेंगे। ओके, नेक्स्ट श्लोक। हरे पुत्रान् दंष्ट्राभ्यां न तु पीडयेत्।
भीतापतन भेदाभ्याम तद्वत् वर्णान् प्रयोजयेत्. वेरी सिंपल श्लोक एंड वेरी वेल नोन. व्याघ्री यथा व्याघ्री पतन भेदाभ्याम गीता दंष्ट्राभ्याम पुत्रान हरेत न पीड़येत. The example you might not seen of Vyagri, but we always see Marjari cat. What she does when she took her child into another house. While taking, what she does, she is very much aware that my child should not fall down or fall down, right? Patana bhedabhyam punascha dantrabhyam, she captures, she grasps that, what is that called? उसके बच्चे को क्या बोलते हैं इंग्लिश में? Cubs. Kitten. The kittens. That cat, grasps that kitten by not enduring the pain for them. Downstrap she catches the kitten with this dantas only. उनके दंत सेम ही है, जो रैट को भी पकड़ते हैं और किटन को भी पकड़ते हैं, दांत तो सेम ही है, लेकिन शी विल बी वेरी मच अवेयर और शी विल बी वेरी मच careful. Why? Not put too much pressure. In the similar way, tadvat varnan prayogayat. In the sense, while pronouncing letters also, we have to be very careful. That is one thing. And we should not, patana bheda. There should not be bhayam also. So she is afraid of patanam, and she is also aware that my child, my kitten should not be get, bitten by me, hurt by me. In the similar way, here that is the idea explained. व्याघ्रिवा मार्जारिवा तीक्ष्ण दंताभ्याम अथवा तीक्ष्ण दंष्ट्राभ्याम. दंष्ट्र का अर्थ होता है दाढ़. दाढ़ को इंग्लिश में क्या बोलते हैं? दांत. लेट्स टेक दंत. स्वशावकान हरन्ति तथावहिता भवति. यथा शिशोः पीड़ा न भवेत् न च शिशु पते. मतलब इतना भी ढीला नहीं छोड़ना है कि शिशु गिर जाए चलते चलते उनके मुंह से, और इतना भी दबोचना नहीं उसको कि उसको कुछ पीड़ा हो गई. तो न शिशोः नाम सः शावकः न पतेत् न पीड़ा तस्य भवेत् न वा भिद्येत तस्य किमपि खण्डनम् इत्यादिकं न भवेत्. तथैव Vidyeta means what? Cut. So pidana bhavet. Pida means there should not be pain for her, child or kitten. It should not be falling down or it should not be cut. बिना दबोचे पीड़ा हो सकती है. So that pida also should not be there. Also it should not fall it down, or also it should not get cuts. तथैव वर्णान् प्रयुञ्, that is just an example. तथैव वर्णान् प्रयुञ्जानः वर्णान् न पीडयेत्. मतलब ऐसा उच्चारण करना है कि अरे बाप रे बाप अलग सा ही उच्चारण निकले, ऐसा नहीं करना. न वर्णान् पीडयेत् न पातयेत् न वा भुञ्जात्. नाम किं? वर्णानाम् अस्पष्टता एव पातः. पातः नाम किम्? If there is no spashtata, clarity in pronunciation, that is called varnapatah. Where patanam means it is not just falling down, it means there is a unmixed clarity in pronunciation. It's called, just a minute. There are only 4 minutes. There is someone in my doors. Okay. So भीता पतन भेदाभ्याम तद्वत् वर्णान् प्रयोजयेत्. अस्पष्टता एव पातः. विकृत उच्चारणम is called cutting, or the भेद means cutting, like विद्येत न विद्येत इति उक्तं खलु. तद्वत् विकृत उच्चारणं न कुर्यात् इति अर्थः. ताभ्यां भीत भेटेन
उच्चारयित्रा सावधानेन भवितव्यम् इति भावः. So whoever is pronouncing words, he should be very much aware while pronouncing the letters. Pidanam doshah. Such a agre vakshate. Now they are going to explain what is pidanam, how the vakta should speak. There are 6 lakshana of that vakta. That would be shown in next few shlokas. Now I think our time is almost samapta. Another one example. यथा सौराष्ट्रिका नारी क्रम तक्रैत्यभिभाषते एवं रंगा प्रयुक्तव्या खे अरा इव खेदया. नेक्स्ट श्लोक इज यथा सौराष्ट्रिका नारी. सो गुजराती लोग इसको कैसे प्रोनाउंस करते हैं जी आपके यहाँ? अनम्यूट करके. I will say takram. हाँ, तक्रम. यथा सौराष्ट्रिका गुजराती लोग, सौराष्ट्र मतलब गुजरात